श्री यतिराजाय विवेकानंद सूरये सच्चित् सुख स्वरूपाय स्वामिने नमः श्री शंकरानंद गुरुपादांबु जन्मने सविलास महामोह ग्राह ग्रासैक कर्मणे। पूर्वस्मिन् दिने अस्माभिः प्रथमप्रकरणे समाधि पर्यन्तस्य ग्रन्थस्य अध्ययनं कृतं। समाधेः लक्षणमपि पूर्वस्मिन् पाठे उक्तम्। अनन्तरम् अयं समाधिः वेदान्तशास्त्रेपि भगवद्गीताप्रभृतिषु ग्रन्थेषु निरूपितः इत्युक्तं ग्रन्थकारैः। ततः परम् इदानीं श्लोकसङ्ख्या 69। अनादाविह संसारे सञ्चिताः कर्मकोटयः अनेन विलयं यान्ति शुद्धो धर्मो विवर्धते इत्यस्ति। तस्य अर्थः अस्य समाधेः अवान्तरफलमाह अनादौ इति। समाधेः किं फलम् इति चेत् मुख्यं फलम् अग्रे स्वयं ग्रन्थकारः वक्ष्यति। इदानीम् अवान्तरफलं वदति। किं तत्? अनादाविह संसारे, अनादौ स्पष्टम् आदिरहिते, इह अस्मिन् संसारे सञ्चिताः सम्पादिताः अर्जिताः कर्मकोटयः, कर्मणां पुण्यापुण्यलक्षणानां कोटयः इत्युपलक्षणम् अपरिमितानि कर्माणि इत्यर्थः। समाधेः इदम् अवान्तरफलं यत् सञ्चितकर्मनाशः। सञ्चितकर्माणि इत्यस्य कोऽर्थः? अस्य संसारस्य अनादित्वात् सर्वस्यापि जीवस्य बहूनि जन्मानि गतानि सन्ति। तर्हि तेषु बहुषु जन्मसु यदर्जितं पुण्यं वा पापं वा तदुभयं सञ्चितं कर्म इत्युच्यते। तानि सञ्चितकर्माणि असङ्ख्यानि विद्यन्ते। एवञ्च असङ्ख्यानि इति वक्तुमेव कोटिशब्दः प्रयुक्तः। अपरिमितानि कर्माणि इत्यर्थः। तानि अनेन समाधिना विलयं यान्ति, विनश्यन्ति, क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे इति श्रुतेः। एवं मुण्डकश्रुतिर्वर्तते। भिद्यते हृदयग्रन्थिः, छिद्यन्ते सर्वसंशयाः, क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे इति। तत्र ज्ञानाग्निना कर्मणां नाशः उक्तः। अत्रापि योऽयं समाधिः निरूपितः, यदर्थं मुमुक्षुः इमं समाधिम् अनुतिष्ठति तस्य समाधेः मुख्यं फलं ज्ञानोत्पत्तिः। ज्ञानोत्पत्तावेव समाधेः पर्यवसानम्। अतः ज्ञानोत्पत्तिः मुख्यं फलं वक्ष्यते। तस्य यत् फलं ज्ञानार्थं क्रियमाणः खलु अयं समाधिः, अतः अस्यापि तत्फलं भवितुमर्हति इति मत्वा ग्रन्थकारः कर्मकोटयः विलयं यान्ति इत्याह। अनन्तरम् अस्मिन्नेव अर्थे ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा यथेधांसि समिद्धोऽग्निः भस्मसात् कुरुते अर्जुन। गीतायां हे अर्जुन, यथा एधांसि अग्निः पचति, अग्निः दहति, अग्निः यत्र अग्निसम्पर्कः जातः तं सर्वमपि काष्ठराशिं दहति, तथैव ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते। सर्वकर्माण्यपि भस्मसात् कुरुते, भस्मीकरोति। कः? ज्ञानाग्निः इति गीतायामपि अयमर्थः उक्तः। शुद्धो धर्मो विवर्धते इत्यस्ति मूले। तस्य अर्थः सविलास अविद्यानिवर्तक साक्षात्कार साधनभूतः धर्मः विवर्धते। शुद्धः धर्मः विवर्धते।
शुद्धो धर्मो नाम कः इति चेत् अयमेव स्वर्गादिजनकेषु कर्मसु अशुद्धिः इति साङ्ख्ययोगाः तत्कर्म दूषयन्ति, अतः तत् शुद्धं न भवति। किन्तु इदं कर्म अथवा अयं धर्मः शुद्धः धर्मः। अयं धर्मः किं करोति? सविलास अविद्यां, सविलास महामोहः इत्युक्तं। सविलास अविद्यां, कार्यसहिताम् अविद्यां निवर्तयति। विद्या ज्ञानं साक्षात्कारः, तस्य साधनं भवति अयं धर्मः। अस्य धर्मस्य सत्त्वे अर्थात् पुनः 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 समाधिः यदा अनुष्ठीयते तदा सः समाधिः अविद्यानिवर्तकसाक्षात्कारे पर्यवस्यति, अतः शुद्धो धर्मो विवर्धते इत्युक्तम्। तत्र किं प्रमाणम् इत्यतः धर्मेति अग्रिमश्लोकः। धर्ममेघमिमं प्राहुः समाधिं योगवित्तमाः वर्षत्येष यतो धर्मामृतधाराः सहस्रशः। अस्य समाधेः अयं विशेषः इत्याह। योगमित्तवाः, योगशास्त्रज्ञाः अपि योगशास्त्रे विस्तरेण अयं समाधिः निरूप्यते, अतः तेषां तत्रैव तात्पर्यम्। अस्माकं तु समाधिनिरूपणे यद्यपि तात्पर्यं नास्ति, किन्तु ज्ञानसाधनत्वात् समाधिः अस्माभिः निरूपणीयो भवति। योगशास्त्रेऽप्युक्तं योगवित्तमाः, अतिशयेन ये योगं जानन्ति योगज्ञाः, ब्रह्मसाक्षात्कारवन्तः अतिशयेन योगं जानन्ति इत्युक्तौ योगस्य फलं साक्षात्कारः इत्युक्तं, तर्हि साक्षात्कारवन्तः इत्येव आयाति। ते इमं समाधिं निर्विकल्पसमाधिं, निर्विकल्पसमाधिः इति अत्रैव शास्त्रस्य तात्पर्यं। सविकल्पसमाधिः तदङ्गतया क्रियते तदन्यत्, निर्विकल्पकसमाधिरेव तात्पर्येण प्रतिपाद्यते। तमिमं निर्विकल्पकसमाधिं धर्ममेघः इति योगज्ञाः प्राहुः। स्पष्टं तदुपपादयति, वर्षति इति। धर्ममेघः इति शब्दः वर्तते, यौगिकोऽयं शब्दः। अतः व्युत्पत्तिः स्वयं ग्रन्थकारेण उच्यते, यतः वर्षत्येष यतो धर्मामृतधाराः सहस्रशः। यतः एषः समाधिः धर्मामृतधाराः, धर्मलक्षणाः अमृतधाराः सहस्रशः वर्षति। मेघः किं करोति? वर्षति। तद्वत् अयं धर्ममेघाख्यः समाधिः तथा धर्मामृतधाराः वर्षति इत्युक्तौ शुद्धो धर्मो विवर्धते इति पूर्वमुक्तम्। अमृतत्वसाधनीभूत ज्ञान साधनं यः शुद्धः धर्मः तं धर्मं निरन्तरं वर्षति, वर्धयति। तथा वर्धने सति अग्रे साक्षात्कारो जायते। क्षणमेकं क्रतुशतस्यापि इति श्रुतेः। श्रुतावपि अस्य समाधेः निरूपणं कृतम्। अथर्वशिखोपनिषत् इति काचित् अप्रसिद्धा उपनिषद् वर्तते। तत्र ओङ्कारस्य ध्यानं निरूप्य अन्ते इदमुच्यते, इदं ध्यानम् एकक्षणं करोति चेदपि महत्फलं भविष्यति। यथा क्रतुशतस्य, क्रतुः यागः, तर्हि यागशतं क्रियते चेत् यत् फलं लभ्यते तत् क्षणमात्रं ध्यानं क्रियते चेत् लभ्यते इति वर्णिता। अतः धर्ममेघं प्राहुः। अतः यस्मात् धर्ममेघामृतं वर्षति, अतः अयं समाधिः धर्ममेघः। इदानीं समाधेः परमप्रयोजनमाह अमुनेति। यदर्थं समाधिः मुमुक्षुणा अनुष्ठेयः तत् मुख्यं फलं दर्शयति। अमुना वासनाजाले निःशेषं प्रविलापिते समूलोन्मूलिते पुण्यपापाख्ये कर्मसञ्चये वाक्यमप्रतिबद्धं सत्प्राक् परोक्षावभासिते करामलकवद्बोधमपरोक्षं प्रसूयते। किं परमं प्रयोजनम्? अमुना इति। अमुना प्रागुक्तेन समाधिना वासनाजाले, तस्य विवरणम् अहंकार ममकार कर्तृत्वाद्यभिमान हेतुभूते ज्ञान विरुद्धे संस्कार समूहे वासना जालम् इत्युक्तम्।
वासना संस्कारः। तर्हि वासनाजालशब्देन संस्कारसमूहः इत्यर्थः उच्यते। स च संस्कारः कीदृशः? यदि शुद्धः तर्हि ज्ञानोत्पत्तौ सः उपकरोति, अशुद्धश्चेत् अवश्यं तज्ज्ञानविरोधी भवति। तस्मात् तम् अशुद्धं संस्कारम् अथवा संस्कारजातं नाशयति अयं समाधिः। स च संस्कारः कथं भवति इत्युच्यते, अहङ्कार ममकार अहमिदं ममेदम् अहङ्कर्ता इत्येवं स्वस्मिन् संसारधर्मान्यः आरोपयति जीवः। किमर्थम् आरोपयति? प्राक्तनसंस्कार एव कारणं। तं संस्कारं ज्ञानविरुद्धः यः संसारस्य पुनर्वर्धने कारणीभूतः संस्कारः तं नाशयति अयं समाधिः। निःशेषं यथा भवति तथा प्रविलापिते विनाशिते लयं गमिते इति यावत्। किं तत्? किं लयं गच्छति? पुण्यपापाख्ये कर्मसञ्चये। पुण्यं पापम् इति द्विविधं यत् कर्म तस्य विनाशे कृते सति समूलून्मूलिते इति वर्तते श्लोके। तस्य अर्थः मूलसहितं यथा भवति तथा उन्मूलिते उद्धृते विनाशिते इति यावत्। मूले समूलोन्मूलिते पुण्यपापाख्ये कर्मसञ्चये। पुण्यपापाख्यः यः कर्मसञ्चयः सः समूलम् उन्मूलितः भवति। अतः तस्य कारणं वर्तते अयं समाधिः। मूलसहितं यथा स्यात् तथा उन्मूलिते। अतः समाधिः यदा निरन्तरम् अनुष्ठीयते तदा क्रमेण प्राक्तनाः अशुभसंस्काराः विनश्यन्ति। एवं सर्वात्मना संस्कारस्य अशुभसंस्कारस्य नाशे सति चित्तशुद्धौ सत्यां ज्ञानम् उत्पद्यते। तेन सर्वस्यापि कर्मणः कारणीभूता अविद्या नश्यति। अतः मूलस्य नाशो यथा स्यात्, कर्मणां मूलं भवति अविद्या, तथा अविद्यां वा तत् जन्यकर्मं वा नाशयति। समूलोन्मूलिते। इदानीं का दशा वर्तते इत्युक्तौ, समाधिना कर्मनाशः क्रियते। कर्म प्रति कारणम् अविद्या इति उक्तं, किन्तु संस्कारः इत्यपि उक्तं। तर्हि संस्कारं नाशयति इति अर्थः ग्राह्यः। यतः एतावता ज्ञानोत्पत्तिर्न जाता। ज्ञानोत्पत्तिः जायमाना वर्तते, ज्ञानोत्पत्तेः निरूपणं क्रियमाणमस्ति। अतः संस्कारसहितं कर्म नश्यति। तेन किम् इति चेत् चित्तं शुद्धं भवति। अस्तु, तेनापि किं? चित्तशुद्ध्या अपि किं जायते? किं प्राप्तव्यमस्ति इति चेत् अग्रिमश्लोके वदति, तदानीं वाक्यमप्रतिबद्धं सत् प्राक् परोक्षावभासिते तदा ज्ञानोत्पत्तिर्भविष्यति। किं समाधिना ज्ञानोत्पत्तिः? ज्ञानोत्पत्तौ समाधिः कारणं भवति वा? अर्थात् ज्ञानं नाम प्रमायाः उत्पत्तौ समाधिः प्रमाणतया कारणं भवति वा इति चेत् न। यतः सा च साक्षात्काररूपप्रमा प्रमाणादेव जायते। किं तत्र प्रमाणं? वेदान्तवाक्यमेव प्रमाणं। किन्तु समाधेः अनुष्ठानात् प्राक् चित्तशुद्धेरभावात् तदानीं तत्त्वमस्यादि वेदान्तवाक्यं प्रमाणम् अस्ति चेदपि केवलं परोक्षज्ञानं जातम्। इदानीं चित्तशुद्धेः सत्त्वात् तद्वाक्यं पूर्वं यत्र परोक्षज्ञानं जातमासीत् तस्मिन् अर्थे अपरोक्षज्ञानमेव जनयति। अर्थात् आत्मैक्यविषयक साक्षात्काररूपां प्रमां जनयति। वाक्यं तत्त्वमस्यादि वाक्यम् अप्रतिबद्धं, पूर्वं प्रतिबन्धः आसीत्, तेन परोक्षज्ञानमेव केवलं जातम्। अप्रतिबद्धं सत् कर्मवासनाभ्यां प्रतिबन्धरहितं, पूर्वम् अशुभं कर्म एवं अशुभाः वासनाः, तस्मात् प्रतिबन्धः कृतः। इदानीं तद्रहितं सत् वाक्यं, अतः
प्रतिबंधे सति सत्यपि कारणे कार्यं न जायते। प्रकृते किं कार्यं? साक्षात्कारः कार्यं। कारणं भवति वेदान्तवाक्यं। सत्यपि वेदान्तवाक्ये साक्षात्काररूपं कार्यं न जातं। कुतः? प्रतिबन्धस्य सत्त्वात्। अत एव उच्यते प्रतिबन्धकाभावः कार्यसामान्यं प्रति कारणम्। इदानीं तु समाधिना सः प्रतिबन्धकः निवर्तितः। तेन प्रतिबन्धरहितं सत् तद्वाक्यं प्राक् परोक्षावभासते, पूर्वं परोक्षतया प्रकाशिते तत्त्वे, अर्थात् जीवब्रह्मैक्यरूपे तत्त्वे करामलकवत्, करस्थित आमलकगोचरमिव, यथा करे स्थित आमलकफलं स्फुटं प्रकाशते तद्वत् अखण्डं ब्रह्म इति इदं तत्त्वं स्फुटं प्रकाशते। अपरोक्षम् अपरोक्षतया तत्त्वावभासन समर्थं बोधम् अर्थात् ज्ञानं प्रसूयते। वाक्यम् अप्रतिबद्धं सत् प्राक् परोक्षावभासिते करामलकवद् बोधम् अपरोक्षं प्रसूयते। कथम् अन्वयः? अपरोक्षं बोधं प्रसूयते, जनयति, अपरोक्षं ज्ञानं जनयति। इदानीं परोक्षज्ञानस्य फलमाह परोक्षमिति। परोक्षं ब्रह्मविज्ञानं शाब्दं देशिकपूर्वकं बुद्धिपूर्वकृतं पापं कृत्स्नं दहति वह्निवत्। अपरोक्षज्ञानस्य तु महत्फलं वर्तते। परोक्षज्ञानं न जातं चेदपि परोक्षज्ञानमपि सफलमेव इत्याह ग्रन्थकारः। अपरोक्षज्ञानस्य यत् महत्फलं तन्माभूत्, तथापि अन्यत् फलं लभ्यते। कथमित्युक्तौ तद्दर्शयति। देशिकपूर्वकं गुरुमुखात् लब्धं शाब्दं तत्त्वमस्याद्यागमजन्यं परोक्षं ज्ञानं ब्रह्मविज्ञानं किं तत् करोति? बुद्धिपूर्वकृतं ज्ञानपूर्वकं यथा भवति तथा कृतं कृत्स्नं समस्तं पापं वह्निवद्दहति। गुरूपदेशेन यद्यपि अपरोक्षज्ञानं प्राप्तव्यं तन्न जातं, परोक्षज्ञानं जातं चेदपि तस्य अयं महिमा वर्तते। तत् कृत्स्नं सर्वमपि बुद्धिपूर्वकृतं पापं नाशयति। अपरोक्षज्ञानफलमाह अग्रे। अपरोक्षात्मविज्ञानं शाब्दं देशिकपूर्वकं संसारकारणाज्ञानतमसश्चण्डभास्करः। अपरोक्षज्ञानस्य तु महत्फलं वर्तते। किं तत्? अपरोक्षेति शाब्दं देशिकपूर्वकं व्याख्यातं पूर्वं तत्त्वमस्यादिवाक्यजन्यम् अपरोक्षात्मविज्ञानम्। अपरोक्षस्य आत्मनः विज्ञानं कीदृशं तत्? संशयविपर्ययरहितम्। इदम् एवं न वा अथवा इदम् एवं न इति संशयोऽपि नास्ति, विपर्ययोऽपि नास्ति। तादृशं यत् ज्ञानं तत् किं करोति? संसारकारणाज्ञानतमसः, संसारस्य कारणीभूतं यत् अज्ञानं तमः, तस्य तमसः चण्डभास्करः। संसारकारणं यदज्ञानमस्ति तदेव तमः। अज्ञानमुद्दिश्य तमः इति तत्र शब्दः प्रयुज्यते। अत्र तु अयमर्थः विवक्षितः। तमः इति शब्देन अन्धकार एव स्वीक्रियताम्। तथापि यथा सूर्यः तमः अन्धकारं निवर्तयति तद्वत् अविद्यारूपं यत् तमः तत्तमः नाशयति। कः तत्र वर्तते सूर्यः इति चेत् ज्ञानमेव। ज्ञात एव अत्र कशब्दः प्रयुक्तः? चण्डभास्करः इत्युक्तं। चण्डभास्करः तीव्रं तपन् यः भास्करः सूर्यः, सः यथा अवश्यमेव तमः नाशयति तद्वत् इदं ब्रह्मात्मैक्य अपरोक्षज्ञानं तदेव भास्करः, चण्डभास्करः। मध्याह्नकालीनसूर्यः बाह्यतमसः चण्डभास्कर इव अज्ञानतमसः निवर्तकः भवति, साक्षात्कारः। ग्रन्थाभ्यासफलमाह इत्थं तत्त्वविवेकं विधाय विधिवन् मनः समाधाय विगलितसंसृतिबन्धः प्राप्नोति परं पदं नरो न चिरात् इत्यस्ति। तस्यार्थः
ग्रन्थाभ्यासफलमाः इत्थमिति नरः इत्थम् उक्तेन प्रकारेण आदितः आरभ्य तत्त्वमस्यादिवाक्यार्थज्ञानाय यद्यदपेक्षितं तत्सर्वमनुष्ठाय तत्त्वविवेकं नाम तत्त्वस्य तत्त्वं ब्रह्मात्मैक्यम् इति असकृदुक्तम् तत्त्वविवेकं तत्त्वस्य ब्रह्मात्मैकत्वलक्षणस्य विवेकं कोशपञ्चकाद्विवेचनं विधाय यदिदम् अखण्डं ब्रह्म तत् कोशपञ्चकेन आवृतं सत् सच्चिदानन्दस्वरूपेण न प्रकाशते तस्मात् कोशेभ्यः विवेचनं कर्तव्यं तथा कृत्वा तस्मिन् तत्त्वे मनस्समाधाय विधिवच्छास्त्रोक्तप्रकारेण विधिवदिति मूले अस्ति विधिवन् मनस्समाधाय इति विधिवत् शास्त्रोक्तप्रकारेण मनस्समाधाय स्थिरीकृत्य किं प्राप्नोति विगलितसंसृतिबन्धः पुरुषः अथवा नरः इति अत्र अस्ति सः नरः विगलितसंसृतिबन्धः पौर्यसमासः विगलितः संसृतिरूपः बन्धः यस्य अर्थात् बन्धात् विमुक्तो भवति अपरोक्षज्ञानेन निवृत्तसंसारबन्धः सन् नरः परं पदं निरतिशय आनन्दरूपं मोक्षं ब्रह्मविदाप्नोति परम् इत्युक्तरीत्या निरतिशय आनन्दरूपं मोक्षं प्राप्नोति कदा प्राप्नोति विलम्बः भवति वा ज्ञानं प्राप्तम् इतोपि कालान्तरे संसारः निवर्तते ब्रह्म प्राप्नोति इति न अचिरादेव मोक्षं न चिरात् विलम्बं विना अविलम्बेन प्राप्नोति सत्यज्ञानानन्दलक्षणं ब्रह्मैव भवति ब्रह्मवेद ब्रह्मैव भवति इति श्रुतेः सच्चिदानन्दस्वरूपं ब्रह्म ज्ञात्वा ब्रह्मवेद अतः सः ज्ञानी ब्रह्मैव भवति इति तत्त्वविवेकप्रकरणस्य अभ्यासस्य फलम् एतावता उक्तम् एतावता प्रथमं प्रकरणं समाप्यते द्वितीयं प्रकरणं भवति महाभूतविवेकः पूर्वमिदमुक्तं प्रकरणपञ्चकस्यापि नाम अन्ते समानं भवति विवेकः इति तथा च तत्त्वविवेकः पूर्वं कृतः इदानीं महाभूतविवेकः क्रियते अत्र सदेव सौम्येदमग्र आसीदेकमेवाद्वितीयम् इति श्रुत्या जगदुत्पत्तेः पुरा यज्जगत्कारणं सद्रूपमद्वितीयं ब्रह्म श्रुतं तस्य अवाङ्मनसगोचरत्वेन स्वतः अवगन्तुम् अशक्यत्वात् तत्कार्यत्वेन तदुपाधिभूतस्य भूतपञ्चकस्य विवेकद्वारा तदवबोधनाय उपोद्घातत्वेन भूतपञ्चकविवेकं प्रतिजानीते सदद्वैतमिति सदद्वैतं श्रुतं यत्तत् पञ्चभूतविवेकतः बोद्धुं शक्यं ततो भूतपञ्चकं प्रविविच्यते इत्यस्ति प्रथमः श्लोकः अस्मिन् प्रकरणे पञ्चभूतविवेकः क्रियते किमर्थं पञ्चभूतविवेकः कर्तव्यो भवति इति चेत् यथा अन्ये वैशेषिकप्रभृतयः तत्तद्भूतगुणानां भूतानां वा निरूपणे नैर्भर्यं दर्शयन्ति न तथा वेदान्तिनः भूतानां वा तद्गतगुणानां वा नैर्भर्यं न दर्शयन्ति न इति द्वयं वा द्विवारमुक्तं चेदेकं त्यज्यतां नैर्भर्यं न प्रदर्शयन्ति वेदान्तिनः किमर्थं पञ्चभूतविवेकः क्रियते इत्युक्तौ पूर्वम् असकृदागतं तत्त्वमस्यादिवाक्यम् इति तत्त्वमसि इति वाक्यं वर्तते छान्दोग्योपनिषदः षष्ठाध्याये तस्य षष्ठाध्यायस्य उपक्रमः भवति सदेव सौम्येदमग्र आसीदेकमेवाद्वितीयम् प्रसिद्धम् इदं वाक्यं तस्य वाक्यस्य अर्थः अवगन्तुं तदा शक्यते यदा स्फुटं पञ्चभूतानि निरूपितानि भवन्ति पञ्चभूतानां निरूपणे कृते सति
तेभ्यः अयमात्मा भिन्नः सदैव सौम्य इत्यादिना यदद्वितीयं ब्रह्म अथवा अद्वितीयः आत्मा उपनिषदि निरूप्यते तद्ब्रह्म अथवा सः आत्मा पञ्चभूतविवेकतः ज्ञातुं शक्यः। तस्मात् येभ्यः विवेचनं कर्तव्यं तान्यपि ज्ञातव्यानि भवन्ति। यस्मात् बन्धात् विमोकः अपेक्षितः सः बन्धोऽपि ज्ञातव्यः, तदानीं विमोचनं कर्तुं शक्यते। किन्तु यस्मात् भेदेन आत्मा ज्ञातव्यः सोऽपि ज्ञातश्चेत् आत्मा ज्ञातुं शक्यः। यथा लोके घटः पटात् भिन्नः इत्युच्यते। घटः पटात् भिन्नः इति कदा ज्ञायते? प्रथमतः पटः कः इति ज्ञातः स्यात्, तदानीमेव पटात् अयं घटः भिन्नः इति ज्ञातुं शक्यं। तद्वत् पञ्चभूतेभ्यः विवेकेन आत्मा ज्ञातव्यः, तदर्थम् आदौ पञ्चभूतानि ज्ञातव्यानि भवन्ति, तदर्थम् अयम् उपक्रमः। व्याख्याने सदैव सौम्येदमग्र आसीत् एकमेवाद्वितीयम् इति छान्दोग्योपनिषदि विद्यमानम् इदं वाक्यम्। अस्य अर्थः विस्तरेण अग्रे वर्ण्यते। इदानीं संक्षिप्य अर्थं वदामश्चेत् सत् एव सौम्य, हे सौम्य इति सम्बोधनं, पुत्रस्य सम्बोधनं करोति पिता, हे सौम्य, हे प्रियदर्शन इति तस्य अर्थः। सम्बोध्य किं कथयति? अग्रे इदं सदैव आसीत्, अग्रे सृष्टेः पूर्वम् इदानीं दृश्यमानं जगत् सदैव आसीत्, केवलं सद्रूपमेव आसीत्। तस्य सतः विशेषणं भवति एकमेवाद्वितीयम्, एकम् एव अद्वितीयम् इत्यादिना। कः अर्थः उच्यते? किमर्थम् अत्र त्रीणि पदानि सन्ति? एकमित्युक्तौ अपि स एव अर्थः, एवकारेण पुनः द्वितीयस्य व्यावृत्तिः क्रियते, स एव अर्थः, पुनश्च अद्वितीयमिति वर्तते, तस्यापि स एव अर्थः। तर्हि त्रिवारं किमर्थमुच्यते इति तु ग्रन्थकारः अग्रे स्फुटीकरिष्यति। एवञ्च शास्त्रस्य यल्लक्ष्यम् अखण्डसच्चिदानन्दस्वरूपं ब्रह्म तदेव अस्मिन् वाक्ये उक्तम्। अस्यां श्रुतौ जगदुत्पत्तेः पुरा यज्जगत्कारणं सद्रूपम् अद्वितीयं ब्रह्म श्रुतं, तस्य तदेव ब्रह्म ज्ञातव्यम्, तस्य ब्रह्मज्ञानस्यैव संसारनिवृत्ति साधनत्वं, किन्तु तत् तथा सुलभतया ज्ञातुं न शक्यते अवाङ्मनसगोचरत्वेन। अवाङ्मनसगोचरं वाचां मनसश्च तद्ब्रह्म विषयो न भवति, अतः अवाङ्मनसगोचरमिति तत्रापि उक्तं वेदान्तसारे। स्वतः अवगन्तुं निर्विशेषत्वेन सर्व इन्द्रिय अविषयः तद्ब्रह्म, अतः अवगन्तुं न शक्यते। तर्हि किं कर्तव्यं? तत् कार्यत्वेन तदुपाधिभूतस्य भूतपञ्चकस्य तस्य ब्रह्मणः कार्यं भवति भूतपञ्चकम्। ततः सृष्टम्, अत एव भूतपञ्चकं तस्य उपाधिभूतम्। उपहितस्य ज्ञानार्थं प्रथमतः उपाधिः ज्ञातव्यो भवति, अतः प्रकृते भूतपञ्चकमेव ब्रह्मणः उपाधिः। तस्मात् भूतपञ्चकं, तस्य भूतपञ्चकस्य विवेकद्वारा तदवबोधनाय, तस्य ब्रह्मणः अवबोधनाय उपोद्घातत्वेन भूतपञ्चकविवेकं प्रतिजानीते सदद्वैतमिति। सदद्वैतं श्रुतं यत् तत् पञ्चभूतविवेकतः बोद्धुं शक्यं, ततः तस्मात् कारणात् भूतपञ्चकं प्रविविच्यते। प्रविविच्यते इत्यस्य अर्थः प्रकर्षेण विविच्यते, तस्याप्यर्थः प्रत्येकं भूतलक्षणम् उक्त्वा तेभ्यः भूतेभ्यः आत्मा भिन्नः इति प्रदर्श्यते। तत्र तावत् आकाशादीनां पञ्चानां भूतानां
गुणतः भेदज्ञापनाय तद्गुणानाः शब्देति। यद्यपि अद्वितीयं ब्रह्मशास्त्रप्रतिपाद्यं तथापि यत् लोके यथा दृश्यते तत् सर्वात्मना वेदान्तिभिः न निराक्रियते। व्यावहारिकं सत्यत्वं परमभिन्नानाम् आकाशादीनां वर्तते। अतः व्यवहारदशायां तान्यपि भूतानि निरूपणीयानि भवन्ति। पारमार्थिकदशायां तु किमपि निरूपणीयं नावशिष्यते। अतः अत्र अत्यन्तं संक्षेपेण ब्रह्मणः सृष्टानां पञ्चभूतानां निरूपणं क्रियते गुणद्वारा। यतः नैयायिकोक्तरीत्या गुणवत्वम् एव द्रव्यस्य लक्षणं। तर्हि कस्मिन् भूते के गुणाः सन्ति इत्यादिकम् अग्रे प्रदर्श्यते। पञ्चानां भूतानां गुणतः भेदज्ञापनाय तद्गुणानाः। गुणाः किमर्थम् उच्यते? ते गुणाः यत्र सन्ति तत् अन्यस्मात् भिन्नम् इति ज्ञातुं शक्यम्। यथा अत्र गन्धः वर्तते तर्हि इयं पृथिवी, अत्र शीतस्पर्शः वर्तते तर्हि इमाः आपः इति व्यवस्था भविष्यति। तद्गुणानाः शब्देति। मूले शब्दस्पर्शौ रूपरसौ गन्धो भूतगुणा इमे एकदवित्रिचतुःपञ्च गुणा व्योमादिषु क्रमात्। तदा अत्र एवं रीत्या पञ्चगुणाः भवन्ति। जानन्ति भवन्तः इदं शब्दः क्रमेण पञ्चभूतानां मध्ये प्रथमतः शब्दः। शब्दगुणकम् आकाशम्। आकाशे केवलं शब्दः वर्तते। ततः परं द्वितीयः गुणः रूपम्। अर्थात् एवं तैत्तरीयोपनिषदि गुणाः पञ्चभूतानि निरूपितानि। आत्मन आकाशसम्भूतः आकाशाद्वायुः, वायुरग्निः, अग्नेरापः, अद्भ्यः पृथिवी इत्येवम्। तत्र शब्दस्पर्शौ रूपरसौ इत्युक्तम्। आकाशे शब्दः एक एव गुणः। अनन्तरं वायौ। वायौ कः गुणः वर्तते? स्पर्शः। अनुष्णाशीतस्पर्शः इत्युच्यते। स्पर्शः इति अयम् आकाशे अविद्यमानगुणः वायौ वर्तते। तर्हि वायौ किं शब्दः नास्ति इति चेत् तथा न। नैयायिकादयः शब्दः केवलम् आकाशे वर्तते इति वदन्ति। किन्तु श्रौतं पन्थानम् अनुसरन्तः एवं वदन्ति शब्दः केवलम् आकाशे वर्तते इति न। इतरेष्वपि भूतेषु शब्दः वर्तते। प्रथमतः यद्भूतम् उत्पद्यते तस्मिन् भूते केवलः शब्दः अस्ति। अग्रिमभूतेष्वपि अयं शब्दः अनुवर्तते। वायौ अपि शब्दः अस्ति। एवमग्रेपि तेजसि, अप्सु, पृथिव्यां पञ्चस्वपि भूतेषु शब्दः वर्तते। अत एव उत्तरोत्तरं गुणानां वृद्धिः। पञ्चभूतानि यदा उत्पद्यन्ते तदा उत्तरोत्तरं शब्दादयः गुणाः वर्धन्ते। तदेव अत्र श्लोके एकदवित्रिचतुःपञ्च गुणाः इत्युक्तम्। अर्थात् आकाशे एक एव गुणः। कः सः? शब्दः। द्वि इत्युक्तौ वायौ गुणद्वयं, शब्दः स्पर्शश्चेति। ततः तेजसि शब्दस्पर्शरूपाणि, अप्सु शब्दस्पर्शरूपरसाः, पृथिव्यां शब्दस्पर्शरूपरसगन्धाः इत्येवं पञ्चगुणाः भवन्ति पृथिव्याम्। तत्र व्याख्याने तत्र तावत् इत्यादिकं जातं। ननु एते गुणाः किं सर्वेषाम् उत एकैकस्य एकैकगुणः इति विमर्शयन् उभयथापि न उभयथापि सर्वत्र सर्वे गुणाः न सन्ति, एकैकस्मिन् एकः गुणः इत्यपि नास्ति। तर्हि कथं वर्तते? प्रकारान्तरमस्ति इत्यभिप्रायेणाः एकदवित्रिचतुःपञ्च गुणाः व्योमादिषु आकाशादिषु क्रमात् उक्तरीत्या एकः गुणः, गुणद्वयं, गुणत्रयम् इति गुणाः भवन्ति।
तदेव प्रकारान्तरं विशदयति। इदानीं ते गुणाः विस्तरशः वक्तव्याः, भूतेषु विद्यमानाः गुणाः। तृतीयश्लोकादारभ्य तद्दर्शयति ग्रन्थकारः। प्रतिध्वनिर्वियच्छब्दः वायौ बीसीति शब्दनम् अनुष्णाशीतसंस्पर्शः वह्नौ भुगुभुगुध्वनिः। एवं प्रतिध्वनिरिति आकाशे तावत् शब्द एव गुणः, स च प्रतिध्वनिरूपः। शब्दः एक एव पुनः वर्तते आकाशे, किन्तु प्रागुक्तरीत्या शब्दः वायुवादिष्वपि वर्तते। तर्हि आकाशस्य किं लक्षणम् इत्युक्तौ शब्दगुणकम् आकाशम् इति अस्मद्रीत्या वक्तुं न शक्यते। तर्हि किं वदामः इति चेत् प्रतिध्वनिः इत्युक्तम्। ध्वनिः अन्यत्र भवतु नाम, किन्तु प्रतिध्वनिः केवलम् आकाशे। एवञ्च प्रतिध्वनिः प्रतिध्वनिरूपः शब्दः आकाशे वर्तते। वायौ शब्दस्पर्शौ, तत्र वायुशब्दमनुकारेण दर्शयति बीसी इति शब्दनम्। अनुकरणशब्दाः इमे भवन्ति। वायुः यदा वाति तदा बीसी इति शब्दः भवति। एवम् उत्तरत्रापि सर्वत्र अग्रे पञ्चभूतानां गुणेषु अनुकरणशब्दाः एव प्रयुज्यन्ते। लोकेपि तादृशशब्दाः भवन्ति। तथा च प्रथमतः आकाशे गुणः उक्तः प्रतिध्वनिर्वियच्छब्दः इति। वायौ बीसीति शब्दनम् अनुष्णाशीतसंस्पर्शः, अर्थात् वायौ बीसी इति शब्दः वर्तते एकः। द्वितीयः गुणः भवति स्पर्शः, स च अनुष्णाशीतस्पर्शः, न उष्णः न वा शीतः। ततः परं वह्नौ भुगुभुगुध्वनिः इति वर्तते। तत्रापि अनुष्णाशीतः संस्पर्शः इति वह्नौ शब्दस्पर्शरूपाणि, वह्नौ त्रयः गुणाः भवन्ति। शब्दस्पर्शरूपाणि तद्वदति। वह्नौ त्रयः गुणाः, ते च क्रमेण विधीयन्ते। वह्नौ भुगुभुगुध्वनिः। वह्नौ प्रथमतः शब्दः उच्यते। भुगु भुगु इति वह्नेः ज्वलनकाले शब्दः श्रूयते, अतः भुगुभुगुध्वनिः इति अनुकरणशब्दः ग्रन्थकारेण प्रयुक्तः। स्पर्शः कीदृशः वर्तते? उष्णस्पर्शवत् तेजः इति प्रसिद्धम्। उष्णः स्पर्शः प्रभारूपम्। अनन्तरं वह्नौ रूपमपि वर्तते। तत् व्याख्यानकारः दर्शयन्ति उष्णस्पर्शः प्रभारूपम् इति। अर्थात् इदं प्रसिद्धं वर्तते। भास्वरशुक्लम् इत्युच्यते। भास्वरशुक्लाख्यं रूपं वर्तते वह्नौ। ततः परं जले, जले कथं गुणाः भवन्ति? शब्दादयः रसान्ताः चत्वारो गुणाः। वह्नौ गुणाः उक्ताः, ततः परं जले गुणाः एवं भवन्ति। शब्दादयः रसान्ताः। कथमित्युक्तौ शब्दः स्पर्शः रूपं रसश्चेति चत्वारो गुणाः। जले बुलुबुलुध्वनिः इति शब्दः उक्तः। एवं तादृश विलक्षणः शब्दः भवति जले प्रवहति सति। शीतस्पर्शः, शीतस्पर्शवत्यः आपः। शुक्लरूपम्, अभास्वरशुक्लं भवति रूपं जले। रसो माधुर्यमीरितं, मधुररसः वर्तते जले। इदं स्फुटं ज्ञायते। भूमौ शब्दादिगन्धान्ताः पञ्चगुणाः तान् उदाहरति भूमौ कडकडाशब्दः इत्यादिना। भूमौ कश्चन अन्यः विलक्षणः शब्दः भवति, स एव कडकडाशब्दः इत्युक्तं ग्रन्थे। भूमौ कडकडाशब्दः काठिन्यं स्पर्शिष्यते। अत्र पञ्चापि गुणाः सन्ति। तत्र गुणानां स्वरूपमात्रं किञ्चित् भिद्यते। कठिनस्पर्शः, मृदुस्पर्शः भवति वायोः अथवा जलस्य।
कठिनस्पर्शः पृथिव्याः नीलादिकं चित्ररूपं तत्र सप्तविधरूपाणि यानि वर्तन्ते नीलप्रभृतीनि रूपाणि तानि सर्वाण्यपि जले पृथिव्यां सन्ति। अग्रे नीलादिकं चित्ररूपं मधुराम्लादिको रसः षड्रसाः अपि तत्र मधुर आम्ल इत्यादयः रसाः अपि पृथिव्यां भवन्ति। गन्धः उच्यते गन्धोऽपि केवलं पृथिव्यां विद्यमानः गुणः। सुरभीतरगन्धौ द्वौ गुणाः सम्यक् विवेचिताः। सुरभीतरगन्धौ सुरभीतरगन्धौ द्वौ इत्यन्तेन उक्तम् अर्थम् उपसंहरति गुणा इति। तत्र गन्धवती पृथिवी स च गन्धः द्विविधः सुरभिः असुरभिश्च उभयविधः गन्धः पृथिव्यां वर्तते। एवं गुणाः सम्यक् विवेचिताः। एवं गुणतः भेदमभिधाय कार्यतो भेदज्ञापनाय तत्कार्याणि ज्ञानेन्द्रियाणि तावदाह श्रोत्रमिति। इतः परं कार्यतः भेदः उच्यते। गुणतः भूतेषु भेदः उक्तः, कार्यतः भेदः उच्यते। कथम् इत्युक्तौ तत्तद्भूतात् यत् तत्तदिन्द्रियं जायते। इदमपि न्यायशास्त्रे प्रसिद्धमेव वर्तते। तत्र शरीरेन्द्रियविषयभेदा इति प्रत्येकस्मिन्नपि भूते शरीरम् इन्द्रियं विषयः इति त्रयं निरूप्यते। इहापि तेषां भूतानां कार्यदर्शनाय प्रथमतः इन्द्रियाणि प्रदर्श्यन्ते। कथं तानि इन्द्रियाणि भवन्ति? श्रोत्रं त्वक् चक्षुषी जिह्वा घ्राणं। श्रोत्रम् आकाशस्य, एवं त्वक् वायोः, चक्षुः तेजसः, जिह्वा अपाम्, एवं घ्राणं पृथिव्याः इति पञ्च इन्द्रियाणि भवन्ति। अग्रे कर्णादिगोलकस्थम् इति वर्तते। एतेषाम् इन्द्रियाणां तेषां स्थानानि व्यापारांश्च दर्शयति कर्णादीति। एवमस्ति मूले कर्णादिगोलकस्थं तत् शब्दादिग्राहकं क्रमात् सौक्ष्म्यात् कार्यानुमेयं तत् प्रायो धावेद् बहिर्मुखम्। इन्द्रियं कुत्र वर्तते इति चेत् प्रत्येकम् इन्द्रियस्य स्थानं वर्तते। तदेव चक्षुः कृष्णताराग्रवर्ती, एवं घ्राणं नासाग्रवर्ती, त्वक् सर्वशरीरवृत्ति इत्येवं न्यायशास्त्रेपि उक्तमेव। अतः कर्णादिगोलकस्थं, कर्णादिगोलकेषु तानि इन्द्रियाणि ज्ञानेन्द्रियाणि विद्यन्ते इत्युच्यते। तत्र स्थित्वा किं करोति? शब्दादिग्राहकम्। इन्द्रियम् अन्यत्, गोलकम् अन्यत्। इदं भवन्तः जानीयुः। यदिदम् अस्माभिः दृश्यते तद् गोलकमात्रं भवति। तावता तदेव चक्षुरिन्द्रियम् इति न मन्तव्यं। तत्र विद्यमानं सूक्ष्मम् इन्द्रियं चक्षुरिन्द्रियं भवति। अत एव तद् इन्द्रियम् अस्माभिः द्रष्टुं सूक्ष्मत्वादेव द्रष्टुं न शक्यते। वयं तु केवलं स्थानमात्रं पश्यामः, अथवा स्थाने एव कदाचित् लोके व्यवहारकाले इदमेव इन्द्रियम् इति व्यवहरामः। वस्तुगत्या तत् इन्द्रियं न भवति। एवञ्च तत्तद्गोलके स्थित्वा चक्षुरादि इन्द्रियं स्व असाधारणं व्यापारं करोति। कर्णादीति इन्द्रियसद्भावे किं प्रमाणमित्याकाङ्क्षायां कार्यलिङ्गक अनुमानमित्याह सौक्ष्म्यादिति। तत्र इन्द्रियं नैव दृश्यते, गोलकमात्रं दृश्यते इत्युक्तं। तर्हि इन्द्रियमिति किञ्चिदस्ति इति कथं ज्ञायते? न दृश्यते इत्युक्तौ प्रत्यक्षं तु न प्रमाणं तत्र। इति चेत् अनुमानमेव प्रमाणम्। सौक्ष्म्यात् कार्यानुमेयं तत् इन्द्रियं सूक्ष्मत्वादेव कार्येण अनुमेयं भवति। कार्यं जायते इत्युक्तौ कारणं विना कार्यं न जायते। अतः कार्यं दृष्ट्वा
तत् कार्यजनकम् इन्द्रियम् अनुमातव्यं भवति। अनुमानञ्च दर्शितं व्याख्याने रूपोपलब्धिः करणजन्या क्रियात्वात् छिदिक्रियावत्। इन्द्रियम् अस्ति इति कथं ज्ञायते? अनुमानेन। एवम् अनुमानं प्रयोक्तव्यं। रूपोपलब्धिः करणजन्या। इन्द्रियाणि न दृश्यन्ते चेदपि इन्द्रियकार्याणि अस्माभिरनुभूयन्ते। कानि तानि कार्याणि? यथा चक्षुरिन्द्रियं स्वीकुर्मश्चेत् रूपज्ञानं। रूपज्ञानम् अस्माकं जायते। कथमिदं ज्ञानं जातम्? अन्धानां तु इदं न भवति। रूपज्ञानमिति एकं कार्यं। कथमिदं कार्यं जातं यदि चक्षुरिन्द्रियं न स्यात्? यतः या क्रिया जायते सा करणपूर्विका। करणं विना कार्यं न जायते। तत्र दृष्टान्तं दर्शयति छिदिक्रियावति। छिदिः इत्युक्तौ छेदनं। छेदनरूपक्रिया कथं जायते? यदि तत्र कुठारो न स्यात्। कुठारे सत्येव छेदनक्रिया। छेदनक्रियां प्रति कुठारः करणम्। तद्वत् इहापि रूपज्ञानम् एवं शब्दज्ञानम् अन्यद्वा तत् ज्ञानरूपं कार्यं जायते इत्युक्तौ तदर्थं किञ्चित् करणं भवेदेव। यथा कुठारेणैव छिदिक्रिया जायते तद्वत् चक्षुषैव रूपज्ञानमिति कार्यं जायते। तस्मात् अदृश्यमानमपि चक्षुरिन्द्रियं रूपज्ञानेन अनुमातुं शक्यम्। रूपोपलब्धिः रूपज्ञानं करणजन्या क्रियात्वात् छिदिक्रियावत्। या क्रिया सा करणजन्या इति व्याप्तिः। एवञ्च तत्तत् ज्ञानम् आदाय तत्तत् इन्द्रियम् अनुमातव्यम्। सौक्ष्म्यात् अपञ्चीकृत पञ्चभूतकार्यत्वेन दुर्लक्ष्यत्वात् इत्यर्थः। कुतः सूक्ष्मं भवति? कुतः स्थूलं न इन्द्रियमिति चेत् इन्द्रियं हि अपञ्चीकृतपञ्चभूतकार्यं पूर्वम् उक्तं। सत्त्वांशैः पञ्चभिस्तेषां क्रमाद्धीन्द्रियपञ्चकम् इत्यादिना पञ्चीकरणात् प्रागेव सूक्ष्मैः भूतैः इन्द्रियाणि उत्पन्नानि। अतः तानि सूक्ष्माणि न दृश्यन्ते। एतेषां स्वभावमाह प्राय इति। मूले प्रायो धावेद् बहिर्मुखम् इति वर्तते। इन्द्रियं प्रायः बहिर्धावति। पूर्वम् एकं वाक्यम् उदाहृतमासीत् कठोपनिषदः। तत्र अयमेव अर्थः अस्ति। पराञ्चिखानि वितरणत् स्वयंभूः तस्मात् परां पश्यति नान्तरात्मन्। एवं सृष्टिकाले एव इन्द्रियाणां सृष्टिः तथा जाता यथा ते बहिरेव गच्छेयुः। बहिर्गमनम् इन्द्रियाणां स्वभावः। अत एव सर्वेपि जनाः लोके तत्तदिन्द्रियेण बहिर्विद्यमानमेव कञ्चिदर्थं जानन्ति। यथा चक्षुः चक्षुः बहिर्विद्यमानं किञ्चित् गृह्णाति। एवं शब्दः अपि इति बहिर्गमनम् इन्द्रियाणां स्वभावः वर्तते। तावता अन्तः नैव गच्छन्ति इति न। अन्तरात्मानं द्रष्टुं तानि असमर्थानि स्युः। तथापि अन्तः विद्यमानं गुणं तु गृह्णन्ति इति अग्रे दर्शयति। यथा पराञ्चिखानि वितरणत् स्वयंभूः इति श्रुतेः इत्यर्थः एतदुक्तम्। प्रायशब्देन सूचितं क्वचित् करणानाम् आन्तरविषयग्राहकत्वं दर्शयति कदाचिदिति। प्रायः बहिर्धावति इन्द्रियं। तेन कदाचित् अन्तः धावनम् अन्तः विद्यमानानां विषयाणां ग्रहणमपि वर्तते इति दर्शितम्। तर्हि कथम् आन्तरविषयाणां ग्रहणमिति दर्शयति। कदाचित् विहिते करणे श्रूयते शब्द आन्तरः प्राणवायौ जाठराग्नौ जलपाने अन्नभक्षणे इति। तस्य अर्थं वर्णयति। करणानां
आन्तरविषयग्राहकत्वं दर्शयति कदाचित् इति द्वाभ्यां श्लोकाभ्यां कदाचित् करणस्य पिधाने कृते सति प्राणवायौ जाठराग्नौ च विद्यमानः आन्तरशब्दः श्रूयते। बहिः विद्यमानः शब्दः श्रोत्रेन्द्रियेण श्रूयते, किन्तु कर्णयोः पिधानं कुर्मः तदानीमपि कश्चन शब्दः श्रूयते, आन्तरशब्दः। कुत्र सा वर्तते? प्राणवायुः सञ्चरति अन्तः, प्राणवायुः शब्दः, एवं जाठराग्नौ विद्यमानः शब्दः, एवञ्च अयम् आन्तरशब्दः, आन्तरशब्देन शब्दः श्रोत्रेण गृहीतः। अग्रे जलपाने अन्नभक्षणे व्यज्यन्ते ह्यान्तरास्पर्शाः मीलने चान्तरं तमः उद्गारे रसगन्धौ चेत्यक्षाणाम् आन्तरग्रहः। जलपाने अन्नभक्षणे च आन्तरस्पर्शाः अभिव्यज्यन्ते। यदा जलं पिबामः, जलं शीतं, तर्हि अत्यन्तं शीतं जलं चेत् इतोपि स्फुटः अनुभवः भवति। यदा जलं पिबामः तदा अन्तः शीतस्पर्शः, अन्तः यं यम् अवयवं जलं स्पृशति तत्र शैत्यम् अनुभवामः। एवम् अन्नभक्षणेपि अन्नं कुत्र गतम् इति वयं स्पर्शेण ज्ञातुं शक्नुमः। एवञ्च जलपाने अन्नभक्षणे च आन्तरस्पर्शाः अभिव्यज्यन्ते। तेन अस्माभिः त्वगिन्द्रियम् अन्तः विद्यमानमपि जानाति, आन्तरस्पर्शं जानाति इति ज्ञायते। अभिव्यज्यन्ते, अभिव्यक्ताः भवन्ति। नेत्रोन्मीलने कृते आन्तरं, नेत्रनिमीलने कृते आन्तरं तमः उपलभ्यते। चक्षुषः आन्तरविषयग्रहणम् उच्यते। चक्षुः बाह्यं पश्यति, किन्तु यदि नेत्रयोः निमीलनं कुर्मः तदानीं किमपि न दृश्यते। तथापि दृश्यते, किं दृश्यते? आन्तरं तमः दृश्यते। सर्वात्मना तमः अनुभवामः नेत्रयोः निमीलने सति। अतः आन्तरतमस्य ग्रहणमिदम्। ततः उद्गारे जाते रसगन्धौ द्वौ गृह्येते। उद्गारः, यथा कदाचित् अधिकं भक्षणं कुर्मः तदा यद् अस्माभिः भक्षितं तत्र रसः गन्धो वा किञ्चित् कण्ठपर्यन्तम् आयाति इति अस्माकम् अनुभवः, अयमेव उद्गारः इत्युच्यते। तदानीं रसः गन्धः आन्तरः अनुभूयते। एवञ्च तत्र आन्तरस्य रसस्य ग्रहणम्, एवम् आन्तरस्य गन्धस्य ग्रहणं जातम्। एवम् इत्यनेन प्रकारेण अक्षाणाम्, अक्षम् इन्द्रियम्, इन्द्रियाणाम् आन्तरग्रहः, अक्षाणाम् इति कर्तरि षष्ठी, आन्तरस्य विषयस्य ग्रहः, ग्रहणम् इन्द्रियकर्तृकम् आन्तरविषयग्रहणं भवति इत्यर्थः। कर्तृकर्मणोः कृति इति एकं सूत्रं वर्तते। तत्र षष्ठी कर्तरि कर्मणि च भवति। जगतः कर्ता कृष्णः, जगतः कृतिः इति उदाहरणं प्रदर्श्यते। तद्वदिहापि अक्षाणाम् आन्तरग्रहः इत्युक्तौ अक्षाणाम् इति कर्तरि षष्ठी, अर्थात् अक्षकर्तृकं ग्रहणम्, इन्द्रियकर्तृकं ग्रहणम् इत्यर्थः। अक्षाणाम् इति कर्तरि षष्ठी, आन्तरस्य विषयस्य ग्रहः भवति, ग्रहणं भवति, तच्च ग्रहणम् इन्द्रियकर्तृकम् आन्तरविषयग्रहणं भवति इत्यर्थः। एवं ज्ञानेन्द्रिय व्यापारान् अभिधाय कर्मेन्द्रिय असत्त्ववादिनं प्रति तत्सद्भावसमर्थनाय तल्लिङ्गभूतान् तद्व्यापारानाह पञ्चेति। ज्ञानेन्द्रियाणि उक्तान्येव, तेषां व्यापारः अपि उक्ताः। अनन्तरम् एतावता कश्चित् एवं मन्येत कर्मेन्द्रियाणि न सन्ति इति। कर्मेन्द्रियाण्यपि सन्त्येव, कर्मेन्द्रिय असत्त्ववादिनं तत्तत् कर्मजनकत्वात् तत्तत् कर्मेन्द्रियसद्भावः। यथा दर्शनरूपकर्मसद्भावात् तत्करणं चक्षुरिन्द्रियं ज्ञायते, एवमेव गमनादिकर्मणामपि सद्भावात्
तज्जनकं कर्मेन्द्रियमपि सिद्ध्यति। अतः कर्मेन्द्रियसद्भावसमर्थनाय तल्लिङ्गभूतान् लिङ्गं ज्ञापकं। किं तत् व्यापाराणाः पञ्चेति। मूले एवमस्ति, पञ्चोक्त्यादानगमन विसर्गानन्दकाः क्रियाः कृषि वाणिज्यसेवाद्याः पञ्चस्वन्तर्भवन्ति। पञ्चक्रियाः भवन्ति। पञ्चेति उक्तिश्च पञ्च अनन्तरम् उक्ति इति पदच्छेदः। उक्ति आदान गमन विसर्ग आनन्दाः आनन्दकाः स्वार्थकप्रत्ययः पञ्चक्रियाः भवन्ति। उक्तिः आदानं गमनं विसर्गः आनन्दश्चेति। तद्व्याख्यानेपि उक्तिश्च आदानञ्च गमनञ्च विसर्गश्च आनन्दश्चेति द्वन्द्वसमासः। उक्त्यादान गमन विसर्गानन्दाख्याः पञ्चक्रियाः प्रसिद्धाः वर्तन्ते। तत्र कां क्रियां किम् इन्द्रियं जनयति इत्यपि प्रसिद्धमेव। यतः उक्तिः नाम वदनं, तर्हि वागेन्द्रियस्य इदं कार्यम्। एवम् आदानम् इत्युक्तौ पाणेः इदं कार्यम्। एवं गमनं पादस्य, विसर्गः वायुविन्द्रियस्य, एवम् उपस्थस्य आनन्दः इति पञ्चक्रियाः प्रसिद्धाः इति शेषः। ननु कृष्यादीनां क्रियान्तराणामपि सत्त्वात् कथं पञ्च इत्युक्तम् इत्याशङ्क्याः कृषि इति। एवं शङ्का जायते, पञ्चक्रियाः अथवा पञ्चकर्माणि उक्तानि, किम् एतावन्त्येव कर्माणि वा? लोके बहुविधानि कर्माणि सन्ति। कृषिः इति एकं कर्म, वाणिज्यमिति अपरं कर्म, एवम् अन्यानि कर्माणि लोके भवन्ति। एतेषां ग्रहणं कुतः न कृतम् इति चेत् तान्यपि कर्माणि अत्रैव अन्तर्भवन्ति। तद् आदानं वा भवति, वदनं वा, गमनं वा, अथवा विसर्गो वा आनन्दो वा, यथा कथञ्चित् तत्तत् कृष्यादिकं कर्म उक्तेषु पञ्चसु कर्मसु अन्तर्भवति इति कारणेन पृथक् गणना न क्रियते। कानि तानि क्रियाजनकानि इन्द्रियाणि इत्यतः वाक्पाणिपादपायूपस्थैरक्षैस्तत्क्रियाजनिः मुखादिगोलके श्वास्ते तत्कर्मेन्द्रिय पंचकम्। इदं प्रसिद्धमेव वर्तते। वाक्पाणीति वागादिभिः अक्षैः तत्क्रियाजनिः तासां क्रियाणाम् उत्पत्तिर्भवति। वागादीनि इन्द्रियाणि तथैव उक्त्यादीनि कर्माणि। अत्रापि उक्तिः करणपूर्विका। प्राक् यथा इन्द्रियं सूक्ष्मत्वान् न दृश्यते कार्यानुमेयम् इत्युक्तं ज्ञानेन्द्रियाणि उद्दिश्य, तद्वदिहापि कर्मेन्द्रियाणि न दृश्यन्ते। तत्तत् कर्म दृष्ट्वा तत्तदिन्द्रियम् अनुमातव्यम्। उक्तिः करणपूर्विका क्रियात्वात्, आदानं करणपूर्वकं क्रियात्वात् इत्येवम्। कार्यलिङ्गकम् अनुमानं द्रष्टव्यं। तस्य कर्मेन्द्रियपञ्चकस्य स्थानान्याः मुखादीति आदिशब्देन करचरणौ बुधशिश्नच्छिद्रे च गृह्येते। यथा ज्ञानेन्द्रियाणाम् एकैकं स्थानं भवति, तद्वत् कर्मेन्द्रियाणामपि तत्र मुखादिगोलकेष्वास्ति। मुखादिगोलकानि तेषां स्थानानि भवन्ति। तत् व्याख्याने प्रदर्शितं विविच्य। यथा मुखादीति वागिन्द्रियस्य मुखं स्थानम्, अनन्तरं करः इति वर्तते। तत्र पाणीन्द्रियस्य करः। एवं वाक् पाणि पाद इत्याख्यस्य कर्मेन्द्रियस्य स्थानं चरणौ। लोकरीत्या तु केवलम् अवयवमात्रं दृश्यते, किन्तु प्रागुक्तरीत्या स्थानम् अन्यत्, इन्द्रियम् अन्यत् इति ज्ञातव्यम्। एवं गुदशिश्नच्छिद्रे, इदं छिद्रद्वयम्, अत्र गुदः शिश्नः इति, एतयोरपि
पा इविन्द्रियस्य स्थानं भवति उदः एवं आनन्द जनकस्य उपस्थेन्द्रियस्य स्थानं भवति शिश्नच्छिद्रम् इति एतानि इन्द्रियाणां स्थानानि भवन्ति। इतः परं मनसः निरूपणम् एतत् अत्र समापयामः। किं प्रश्नाः सन्ति वा? किं समापयामः? आं महोदय। अस्तु। अखण्डं नमः श्री शङ्करानन्द गुरुपादाम्बुजन्मनि सविलास महामोह ग्रासैककर्मणि। नमो नमः महोदय। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपान्